ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हल् सन्धिप्रकरणं पठन्तः भवामः। प्रकरणस्यास्य प्रथमः पाठः गतपाठः प्रवृत्तः। तस्मिन् प्रथमे पाठे वयं स्तोश्चुनाश्चुः इति सूत्रम् आरब्धवन्तः स्मः। तस्य सूत्रस्य पठनम् आरब्धवन्तः स्मः। सूत्रस्य पदच्छेदः अस्माभिः दृष्टः, सूत्रगतः विशिष्टः समासविचारः कृतः, सूत्रार्थः च विचारितः। एवञ्च सकारतवर्गयोः शकारच्चवर्गाभ्यां योगे शकारचवर्गौ स्तः इति तत्र सूत्रस्य अर्थः दृष्टः। तत्र यथासङ्ख्यमनुदेशसमानां स्थानिनाम् आदेशानां च विषये स्थान्यादेशाः ये वर्तन्ते तेषां विषये प्रवर्तते सः नियमः। ये तु तावत् ते वर्णाः सन्ति यैः योगः अपेक्षितः वर्तते, अर्थात् येषां सन्निधिः अपेक्षिता वर्तते, अव्यवहिता सन्निधिः अथवा अव्यवहितः योगः अपेक्षितः वर्तते येषां वर्णानां, तेषां सन्दर्भे तु यथासङ्ख्यनियमः न प्रवर्तते इति अयं नियमः अस्माभिः पठितः श्रुतः एतावता। यद्यपि सः यौगिकानां वर्णानां कृते सः नियमः न प्रवर्तते इत्यत्र मानं किं, मानम् अर्थात् अत्र प्रमाणं किं, विनिगमकं किं, लिङ्गं किं, तत्सर्वम् अग्रिमे सूत्रे कथयिष्यते इति व्याख्यात्रापि उक्तमासीत्। वयमपि अग्रिमे सूत्रे तद् ज्ञास्यामः। एवं किल। तत्र एकम् उदाहरणं च अस्माभिः साधितं। रामश्चिनोति, रामस् चिनोति। रामशब्दात् प्रथमाविभक्तेः एकवचने सुप्रत्ययः, सुप्रत्ययस्य सु इत्यस्य स इति अवशिष्यते। रामस्, रामस् चिनोति इति रामस् इत्यत्र स अस्ति। स्तुः, तस्य स्तोः स्थाने कः भवति? श्चुः। स्तौ सकारः प्रथमः, अतः श्चौ यः प्रथमः अस्ति शकारः स एव अस्य सकारस्य स्थाने आगत्य तिष्ठति। श्चुना योगः अपि अस्ति। कः सः? चिनोति इत्यस्य चकारः। स च न प्रथमः अपेक्षितः। तत्र यथासङ्ख्यनियमस्य अप्रवृत्तिद्वारा अप्रवृत्तिः भवति इति सिद्धान्तश्रवणात्। सम्यक्। अन्यथा तत्र प्रथमस्य एव योगः स्यात् अपेक्षितः। अतः रामस् एतदनन्तरं यदा प्रथमः एव तत्र श्चुवर्णेषु शकारः भवति स्म परतः, तदा एव सकारस्य स्थाने शकारः। अतः तत्तु अत्र न सम्भवति इति। एवं किल। परन्तु ततः प्राक्तनमपि एकम् उदाहरणं तत्र दत्तमस्ति। रामश्येते, तदपि साधितं खलु अस्माभिः। रामश्येते, रामस्य शेते इति स्थिते कथयति शकारेण योगात् सकारस्य शकारः, नाम श्चुना इत्यत्र शकारेण योगः कृतः वर्तते। अतः तस्यापि तत्र सिद्धिः भवति। प्रायः इदम् उदाहरणं गतपाठे त्यक्तम् अभूत् वा इति अहं स्मरामि। अस्तु, त्यक्तं चेत् अधुना पश्यामः। रामश्येते नाम रामस् शेते, पूर्वदेव अत्र सुप्रत्ययः सकारस्य स्थाने स्तोश्चुनाश्चुः इत्यनेन शकारः आगच्छति। कुतः? श्चुना योगः अस्ति। सः श्चुः कः? शेते इत्यस्य शकारः। अतः सकारस्य स्थाने श्चुवर्णेषु प्रथमः एव शकारः आगच्छति। रामश् शेते, रामश्येते इति रूपं सिद्धं भवति।
एवं खलु शकारेण योगात् सकारस्य शकारः इत्युक्तं। तदनन्तरम् अस्माभिः पठितमासीत् किं श्चुनायोगे इत्यत्र न यथासङ्ख्यम् इत्यस्य प्रयोजनं दर्शयितुं सकारस्य चकारयोगेऽपि उदाहरति रामश्चिनोति इति। रामश्चिनोति इति स्थिते चवर्गयोगात् सकारस्य शकारः श्चुनायोगे इत्यत्रापि यथासङ्ख्याश्रयेण तु इह सकारस्य शकारयोगाभावात् शकारो न स्यात् इति भावः। एतावान् विषयः अस्माभिः पठितः आसीत् गतपाठे। नाम श्चुनापि योगे सति यदि यथासङ्ख्यनियमः आश्रियेत वा न वा, यथा रामश्येते इति दृश्यते, तत्र येन शब्देन योगः अपेक्षितः सः अपि प्रथमः एव, शेते इत्यस्य शकारः। परन्तु सः तु संयोगवशात् लब्धः, परन्तु स एव नियमः इति नास्ति। यदि स एव नियमः अभविष्यत् तर्हि रामश्चिनोति इत्यत्र सकारस्य शकारः भवितुमेव नार्हति। कुतः? यतः श्चुवर्णेषु प्रथमः शवर्णः परतः नास्ति। अतः सम्यक्। अतः येषां वर्णानां योगः अपेक्षितः अस्ति स्तुना सह, स्तोश्चुनाश्चुः इत्युच्यते खलु। स्तुना सह योगः, स्तुना सह श्चोः योगः अथवा स्तुवर्णाः ये सन्ति तैः सह श्चुनायोगः यः अपेक्षितः, ते श्चुवर्णाः अर्थात् शकारचवर्गाः यथासङ्ख्यं नैव प्रवर्तन्ते। यथासङ्ख्यनियमस्तु स्थान्यादेशविषये एव अत्र प्रवर्तते इति अस्माभिः दृढतया बुद्धौ सिद्धान्तः उपस्थापनीयः। सम्यक्। अयं विषयः गतपाठे चर्चितः। एकं हरिष्येते इति उदाहरणं न साधितं, तदपि अधुना साधितं, तत्रापि विशेषो नास्ति। श्चुनायोगे सकारस्य स्थाने शकारः अर्थात् श्चुत्वम्, अतः रामश्येते इति सिद्ध्यति इत्यर्थः। तावदेव। सम्यक्। तत्र अग्रिमम् उदाहरणं द्रष्टव्यम् अस्ति। एतावान् विषयः गतपाठे पठितः। अधुना तावत् हल्सन्धिप्रकरणस्य द्वितीयः एषः पाठः आरब्धः भवति। अस्मिन् द्वितीये पाठे तदेव स्तोश्चुनाश्चुः इत्यत्र अवशिष्टानि यानि उदाहरणानि सन्ति तानि उदाहरणानि आदाय चिन्तनं क्रियते। नाम तेषाम् उदाहरणानां रूपसिद्धिः क्रियते इत्यर्थः। सच्चिदिति अर्थात् मूले उदाहरणं प्रदत्तं तद्द्रष्टव्यम्। मूले उदाहरणमस्ति सच्चित्। कथयति सत् चित् इति स्थिते एषा स्थितिरस्ति इत्यर्थः। एवं खलु। श्चित्वस्य असिद्धत्वात् जष्ट्वेन तकारस्य दत्वे, नाम यद्यपि स्तोश्चुनाश्चुः इत्यस्य कृते यदपेक्षितं तत्सर्वमस्ति, सत् चित् इत्यवस्थायामपि अस्ति। एवं खलु। परन्तु तत्र वस्तुतः सूत्रप्रक्रिया अथवा सूत्राणि यानि, सूत्रक्रमः यः वर्तते तस्मिन् सूत्रक्रमे सूत्राणां प्राप्तिः एवं भवति। कथं भवति तद्बोधयति। सत् चित् इति स्थिते श्चुत्वस्य असिद्धत्वात् जष्ट्वेन तकारस्य दत्वे इति। तत्र श्चुत्वम् असिद्धं भवति कस्य दृष्टौ? जष्ट्वस्य दृष्टौ। कुतः? यतः त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वं भवति इत्यतः। त्रिपाद्यां स्तोश्चुनाश्चुः क्व वर्तते इति अष्टमाध्यायस्य चतुर्थपादस्य 40 सूत्रं भवति। किं? स्तोश्चुनाश्चुः। जष्ट्वविधायकं शास्त्रं किं? जरां जशोन्ते। तत् त्रिपाद्यां क्व भवति? 39 सूत्रं भवति। परन्तु द्वितीये पादे न तु चतुर्थे पादे इति स्मर्तव्यम्। अतः पूर्वं शास्त्रं किं? जष्ट्वविधायकम् अर्थात् जराञ्जशोन्ते इति। परशास्त्रं किं? परशास्त्रं तत्र
भवति स्तोश्चुनाश्चुः। अतः पूर्वस्य परस्य शास्त्रस्य असिद्धत्वम् अस्ति। अतः श्चुत्वेन श्चुत्वविधायकं सूत्रं स्तोश्चुनाश्चुः इति सूत्रमेव नास्ति झलाञ्जषोन्ति इति दृष्ट्या, तर्हि तेन विधीयमानं श्चुत्वमपि नास्ति तद्दृष्टौ। अतः अत्र आदौ झलाञ्जषोन्ते इत्यनेन जष्ट्वं विधीयते। कस्यां स्थितौ? सत् चित् इत्यवस्थायाम्। अतः कथयति जष्ट्वेन तकारस्य दत्वे, नाम सत् इत्यत्र यः तकारः तस्य स्थाने दकारो भवति इत्यर्थः। अतः का स्थितिः जायते? सद् चित्। एवं खलु कथयति अग्रे। तस्य श्चुत्वेन जकारे, अधुना श्चुत्वं भवति। सद् चित् इत्यवस्थायां स्तोश्चुनाश्चुः। स्तुः कः? सद् इत्यत्र विद्यमानः दकारः। श्चुः कः? येन योगः अपेक्षितः सः श्चुः कः? केन श्चुना योगः अस्ति इति चेत् चित् यत्र विद्यमानेन चकारेण योगः अस्ति। अतः अस्य दकारस्य स्थाने श्चुः भवति। अर्थात् तत्र यथासङ्ख्यं जकारः तत्र दकारस्य सद् इत्यत्र त थ द तृतीयस्थानीयः खलु चवर्गे। अतः यथासङ्ख्यवशात् चवर्गादपि च छ ज तृतीयस्थानीयः एव अस्य स्थाने आगच्छति। अतः का स्थितिः? सज् चित् इति स्थितिः लभ्यते। सज् चित् इत्यवस्थायाम् अग्रे उच्यते खरिच इति चर्त्वेन तस्य चकारे रूपं, नाम खरिच खरिपरे झलाञ्चरः स्युः। एतत् सूत्रमग्रे पठिष्यते। पुनः चर्त्वेन प्रकृते चकारः लभ्यते। अतः जकारस्य स्थाने चकारः आगच्छति। खरिपरे झलाञ्चरः स्युः, तत्र जकारस्य स्थाने चकारः आगच्छति स्थानसाम्यात्। चर्तुम् अग्रे पठनीयमस्ति इति उक्तमेव, परन्तु वस्तुतः प्रक्रियायाः एषः क्रमः। अत्र च श्चुत्वं जातमेव मध्ये, यद्यपि अन्तिमं रूपं चर्त्वेन लब्धम्। अतः खरिच इत्यनेन जकारस्य स्थाने चर्त्वविधानद्वारा चकारः लभ्यते। अतः सच् चित् मेलनेन सच्चित् इति रूपं सिद्ध्यति। एवं वा न वा? यद्यपि साक्षात् सत् चित् इत्यत्र यदि तकारस्य श्चुत्वं कुर्मः तदापि तस्य तकारस्य स्थाने यथासङ्ख्यनियमाश्रयणेन चकारः लभ्यते सच्चित्। परन्तु वस्तुतः सूत्रक्रमानुसारिणी प्रक्रिया एषा। अत्र आदौ सत् चित् इत्यत्र जष्ट्वं प्राप्नोति, ततः श्चुत्वं भवति, ततः खरिच इत्यनेन चर्त्वं भवति। एवञ्च सच्चित्। परन्तु खरिच इत्यनेन नाम चर्त्वेन यस्य रूपसिद्धिः जायते, अतः इदम् उदाहरणं श्चुत्वस्य न युज्यते इति तु न कथनीयं। कुतः? मध्ये श्चुत्वमपि खलु जातं वर्तते। श्चुत्वं यदि न स्यात्, च स्थाने यदि ज न स्यात्, तर्हि खरिच इत्यस्य प्रवृत्तिर्न स्यात्। ज स्थाने यदि द स्थाने यदि ज न स्यात् तर्हि खरिच इत्यस्य प्रवृत्तिरेव न स्यात्। यतः खरि दकारस्य अन्तर्भावो न भवति। खरिपरे झलाञ्चरः चरि दकारस्य अन्तर्भावो न भवति। अतः चर्त्वेन चकारः यदि अपेक्षितः तर्हि आदौ तत्र श्चुत्वेन भाव्यमेव। अतः प्रकृते श्चुत्वस्य इदम् उदाहरणं सम्भवत्येव। अन्तिमं रूपं चर्त्वेन लब्धं स्यान्नाम, परन्तु मध्ये श्चुत्वस्यापि अत्र कार्यमस्ति इति कृत्वा श्चुत्वस्य प्रकरणे अथवा श्चुत्वार्थम् इदम् उदाहरणम् अत्र उदाह्रियते इत्यर्थः। ज्ञायते? ततः अग्रे उच्यते शारङ्गिञ्जय इति स्थिते तृतीयम् उदाहरणमस्ति खलु मूले शारङ्गिञ्जय।
तृतीयं चतुर्थं हरिष्येते रामश्चिनोति सच्चित् शारङ्गिञ्जय इति तत्र स्थितिं दर्शयति किं शारङ्गिन् जय तत्र नकारान्तः शब्दः सम्बोधने इत्थमुच्यते हे शारङ्गिन् यदा स्वामी इत्यत्र स्वामिन् इति नकारान्तः शब्दः भवति तस्य सम्बोधने एवमुच्यते हे स्वामिन् तद्वदत्रापि नकारान्तस्य अस्य सम्बोधनं कथं हे शारङ्गिन् जय त्वं जय तव जयः भवति सर्वत्र इत्यर्थः एवं खलु कथयति शारङ्गिन् जयति स्थिते चवर्गयोगात् नकारस्य श्चुत्वं ञकारः इति शारङ्गिन् इत्यत्र स्तुः कः नकारः केन श्चुना योगः कृतः वर्तते सः श्चुः कः इति जकारः अतः यथासङ्ख्यनियमात् नकारस्य स्थाने कः आगच्छति तथ दध न पञ्चमः अतः च छ ज झ ञ पञ्चमः एव तत्र चवर्गवर्णः अस्य स्थाने आगमिष्यति अतः शारङ्गीञ जय शारङ्गीं जय इति सन्धियुक्तं कार्यम् अत्र सिद्ध्यति सन्धियुक्तः प्रयोगः अत्र सिद्ध्यति इत्यर्थः सम्यक् इति एतावान् विशेषः स्तोश्चुनाश्चुः इत्यस्मिन् सूत्रे वर्तते अत्र तु कतिपयानि उदाहरणानि दत्तानि इतोपि अन्यानि बहुविधानि उदाहरणानि द्रष्टुं शक्नुवन्ति एवं खलु तदर्थं वयं यदा यदा शास्त्रे तानि उदाहरणानि आगच्छन्ति भवन्ति तत्र बुद्धिः कर्तव्या अत्र कः सन्धिः केन सूत्रेण कार्यं कथं कार्यं च जातं वर्तते इत्यादि सर्वम् अस्माभिस्तत्र भवति अवधेयम् समीचीनम् इदानीं एतावान् विशेषः एतत् सूत्रस्थः सम्पन्नः अधुना अग्रिमं सूत्रम् अस्माभिः पठनीयम् अस्ति तत्र अष्टाध्याय्याः क्रमं यदि पश्यन्ति स्तोश्चुनाश्चुः 40 सूत्रमस्ति 41 अग्रिमं सूत्रं भवति तत्र अष्टुनाष्टुः तदनन्तरं भवति नपदान्ताट्टोरनाम् तदनन्तरं भवति तोषि तदनन्तरम् अस्ति शात् अतः अष्टाध्याय्यामपि पुरतः स्थापयन्तु अत्र च बुद्धिं कुर्वन्तु अयमेव क्रमः खलु सकृद्द्रष्टव्यः एकक्षणम् आम् क्रमः इत्थमेव अस्ति कथं स्तोश्चोनाश्चुः ततः पूर्वं तोर्लि इति पठ्यते खलु ततः ष्टुनाष्टुः नपदान्ताट्टोरनां तोषि शात् इत्यस्ति अतः शात् इति सूत्रम् अस्ति अस्माभिः पठनीयम् तत्र पञ्चमी विभक्तिः भवति अस्मिन् पदे कस्मिन् पदे शात् इत्यस्मिन् पदे कस्य शब्दस्य एषा पञ्चमी विभक्तिः भवति इति जिज्ञासायां श इति वर्णस्य अकारान्तस्य पञ्चमी विभक्तेः एकवचनं भवति शात् कुतः यथा रामशब्दस्य रामात् इति खलु भवति तद्वदेव अत्र श इति शब्दस्य पञ्चमी विभक्तेः एकवचने शात् इति भवति सम्यक् तर्हि तत्र किं किम् अनुवर्तते तद् द्रष्टव्यम् इतः प्रथमम् एव सूत्रं पठितम् अस्ति तोषि इतः पूर्वं तस्मात् सूत्रात् तोः इत्यनुवर्तते ततश्च नपदान्ताट्टोरनाम् इत्यस्मात् सूत्रात् न इत्यनुवर्तते सम्यक् तत्र न इति नपदान्ताट्टोरनाम् इत्यनेन यद् अनुवर्तते तेन
ज्ञायते यत् एतेन कार्येण कस्यचित् कार्यस्य निषेधः वक्ष्यते इति। कस्य निषेधः तत्तु ज्ञास्यते। भवतु नाम व्याख्यातारं पश्यामः। किं कथयति? न पदान्तात् इति पूर्वसूत्रात् नेत्यनुवर्तते स्तोश्चुनाश्चुः इत्यतः तोरिति चुरिति च अनुवर्तते, तोः इत्यपि अनुवर्तते, चुः इत्यपि अनुवर्तते इति कथयति एषः। सम्यक्, अस्तु, भवतु। ततः न तु सकारः शकारश्च इति। नाम स्तोश्चुनाश्चुः इत्यस्मात् सूत्रात् तोः इति चुः इति च अनुवर्तते। सकारः शकारः, सकारः क्व वर्तते? स्तोः इत्यत्र वर्तते। शकारः क्व च वर्तते? श्चु इत्यत्र वर्तते। अतः तयोः अनुवर्तनं न भवति, परन्तु तोः इत्यस्य चुः इत्यस्य च अनुवर्तनं भवति इत्यर्थः। अस्तु, तर्हि कथं सूत्रार्थः? अग्रे किं कथयति? शात् इति दिग्योगे पञ्चमी इति। नाम तस्मादित्युत्तरस्य इति परिभाषा अत्रोपतिष्ठते इत्यर्थः। अग्रे कथयति परस्य इत्यध्याहार्यं। नाम तदेव तस्मादित्युत्तरस्य इति परिभाषाबलादेव अत्र तादृशः अर्थः लभ्यते इत्यर्थः। परस्य यद्विहितं तत्तस्य आदेरबोध्यम् इत्यपि खलु वयं जानीमः। परस्य इत्यप्यध्याहार्यम् इत्युक्तवान्। आदेः परस्य इत्यपि परिभाषा अस्माभिः पठितैव वर्तते। अतः परस्य इत्यस्यापि अत्र अध्याहारः कर्तव्यः इत्यर्थः। सम्यक्, तदाह किमाह तत् श्रोतव्यम्। शात् परस्येत्यादिना सूत्रार्थं पश्यन्तु। शात् परस्य, शात् इत्यत्र शकारात् परतः अकारः उच्चारणार्थः अस्ति इत्यपि न विस्मर्तव्यम्। तत्र व्यञ्जनमेव विवक्षितं, स्वरस्तु नास्ति, स्वरांशस्तु नास्ति। शात् परस्य नाम तद् मूले उक्तं शात् परस्य तवर्गस्य च्युत्वं न स्यात्। नाम शकारात् परतः यः तवर्गः तस्य च्युत्वं न भवति इति। नाम स्तोश्चुनाश्चुः इत्यस्य निषेधः अयम्। वा न वा? सूत्रार्थः ज्ञातः। इदानीम् उदाहरणं द्रष्टव्यम्। किम् उदाहरणं? विष्णः, प्रश्नः। आदौ विष्णः इति साधनीयं। विष्णः इत्यस्य रूपसिद्धिं कथयति आदौ। किं कथयति? विच्छगतौ इत्यस्ति सूत्रं। क्षन्तव्यः, इत्यस्ति धातुः। कः धातुः? विच्छ इति धातुः। कथयति? यज याच यत विच्छप्रच्छरक्षो नङ् इति नङ्। अनेन सूत्रेण नङ् इति प्रत्ययो भवति इत्यर्थः। का स्थितिर्जायते? विच्छ न। सम्यक्। ततः अग्रे कथयति छोषूडनुनासिके इति छस्य शः। नाम विच्छ इत्यत्र यः छकारः अस्ति खलु, तस्य छकारस्य शकारादेशः भवति। का स्थितिः जायते? विष् न। छस्य शः अर्थात् व्यञ्जनमात्रः शकारः, न तु अकारसहितः शकारः इत्यर्थः। केन? छोषूडनुनासिके इत्यादिना सूत्रेण। यदा छकारः एव न स्थितः तर्हि विच्छ इत्यत्र चकारोऽपि न तिष्ठति। सः वर्तते तुक्। छेच इत्यनेन विधीयते। छकारे परतः एव सः तुक् तिष्ठति। तस्य सन्धिद्वारा तत्र चकाररूपेण श्रवणं जायते, विच्छ इति। अतः छकारः नास्ति चेत् चकारोऽपि स्वयमेव गच्छति। निमित्तापाये नैमित्तिकस्याप्यपायः इति न्यायेन। अतः छकारस्य शकारः जातश्चेत् चकारोऽपि न तिष्ठति। छकारकारणेनैव मध्ये चकारः तुग्रूपः, यः तुकः सकाशात् लब्धः वर्तते, तुकः स्थाने चकारादेशेन यः चकारः मध्ये लब्धः वर्तते, धातौ इत्यर्थः। धातौ उच्यमानं वर्तते मया। अतः तत्र विच् छ
इति आसीत्, अधुना विश् इति सम्पन्नं। ततः नङ् प्रत्ययस्तु कृत एव वर्तते, केन? यजयात् इत्यादिना। अतः का स्थितिः जाता? विश् न। अग्रे कथयति ङित्वान्न गुणः, नाम विश् न इत्यवस्थायां पुगन्तलघुः पदस्य च इत्यनेन सूत्रेण धातोः लघुपदगुणः प्राप्तः। एवं किल? लघुपदगुणः यदि स्यात्, लघुपदगुणस्य आशङ्का क्रियते, परन्तु लघुपदगुणः यदि स्यात् तर्हि वेष्णः इति रूपं स्यात्। रूपं किमपेक्षितं? विष्णः इति। अतः तत्र उच्यते ङित्वान्न गुणः। ङित् कः? नङ्। ङित् प्रत्ययः यदा परतः भवति तदा गुणः न भवति। केन? निषेधः उच्यते। ङिति च इत्यनेन सूत्रेण निषेधः उच्यते इत्यर्थः। सम्यक्। अतः तत्र ङित्वाभावात् गुणः अत्र ङित् कारणात्, नङः ङित् कारणात् पुगन्तलघुपदस्य च इत्यनेन प्राप्तः गुणः अपि अत्र न भवति इत्यर्थः। सम्यक्। विष्ण इति स्थितिः तत्र कथयति अग्रे। किम्? अत्र शकारयोगात् विष्ण इति षकारेण योगः अस्ति खलु। स्तोश्चुनाश्चुः इत्यस्य कृते यः अपेक्षितः सः अस्ति खलु। तवर्गीयनकारस्य नाम स्तुः अस्ति यः, कः? नकारः। श्चुत्वेन ञकारे प्राप्ते निषेधः। नाम स्तोश्चुनाश्चुः इत्यनेन नकारस्य स्थाने ञकारः प्राप्यमाणः आसीत्। सः यदि स्यात् तर्हि तु विष्ण्यः इति अनिष्टः प्रयोगः स्यात्। अत एव शात् इत्यनेन निषेधः कृतः। अतः अस्य नकारस्य श्चुत्वं न भवति। एतेन च एषापि स्पष्टता जायते यत् येन वर्णेन योगः कर्तव्यः सः परपदे एव भवतु इति न, नाम स्तोः परतः एव भवतु इति न, स्तोः पूर्वमपि भवितुमर्हति। अत्र स्तुः कः? नकारः विष्ण इत्यवस्थायां। येन योगः अपेक्षितः श्चुना सः पूर्वमस्ति खलु षकारः। अतः षकारेण योगे सति श्चुत्वं न भवति। अन्यथा अत्र श्चुत्वे सति ञकारप्राप्तौ विष्ण्यः इति अनिष्टः प्रयोगः भवति स्म। सः अनिष्टः प्रयोगः मा भूत्, अर्थात् न भवेत्। एतदर्थं तत्र अयं निषेधः आरब्धः विष्णः इति कथयति। पूर्वसूत्रे श्चुनायोगे इत्यत्रापि यथासङ्ख्याश्रयणे तु, नाम श्चुनायोगे सति, नाम स्तोश्चुनाश्चुः इत्यत्र येन योगः अपेक्षितः भवति, श्चुनायोगः योगे सति एवं खलु। यदि तथा तत्र नाम यथासङ्ख्यनियमः तत्रापि आश्रीयेत यदि, तर्हि तु इह तवर्गीयस्य नकारस्य, नाम विष् न इत्यत्र तवर्गीयः यः नकारः अस्ति, चुनायोगाभावेन, नाम यथासङ्ख्यनियमः खलु तर्हि अपेक्षितः, तर्हि चुन अर्थात् तत्र चवर्गे अपि तथा दध न यथा तथा दध न यथा पञ्चमस्थानीयः भवति, तद्वत् चवर्गस्थः अपि पञ्चमस्थानीयः एव अपेक्षितः। च छ ज झ ञ क्व विष् इत्यत्र यत्र षकारः अस्ति, परन्तु अत्र तथा नास्ति। अतः नस्य चुनायोगाभावेन चुत्वस्य अप्रसक्ततया, नाम चुत्वस्य अत्र प्राप्तिरेव न तर्हि भवति, तन्निषेधो व्यर्थः स्यात्। तर्हि प्राप्तिरेव न भवति, तर्हि अयं निषेधः अपि व्यर्थः एव अभविष्यत्। कः? शात्। अतः शात् इति निषेधेन इदं ज्ञायते यत् तत्र यथासङ्ख्यनियमः श्चुत्वे कार्ये कर्तव्ये श्चुनायोगे सति नाश्रीयते। अथवा यैः वर्णैः योगः कर्तव्यः भवति अथवा योगः अपेक्षितः भवति। केषां वर्णानां योगः अपेक्षितः भवति? षकारस्य च वर्गस्य च। तत्र यथासङ्ख्यनियमः
नाश्रीयते। आम्, स्थान्यादेशानां तु यथासङ्ख्यनियमः आश्रीयत एव, तत्र तु संशयो नास्ति। सम्यक् तदेव यद् गतसूत्रे उक्तं, यत् यथासङ्ख्यनियमः कुतः नाश्रीयते, तत्र ज्ञापकं किम् अथवा प्रमाणं किम् इत्येतत् तद् उत्तरसूत्रे वक्ष्यते इति तत्र उक्तमासीत्, तद् इदानीम् उक्तं, शात् इत्यनेन उक्तं वा न वा? यतः शात् परस्य तवर्गस्य च्युत्वस्य निषेधः उक्तः। यदि यथासङ्ख्यनियमः स्यात् तर्हि शकारेण तवर्गेण कदापि योगः एव न भवितुमर्हति स्म। तवर्गेण सह तवर्गस्य एव योगः अपेक्षितः भवति स्म, परन्तु तथा चेत् तर्हि अयं निषेधः एव व्यर्थः भवति स्म। कः? शात् इति। अतः सोऽयं निषेधः व्यर्थः न स्यात्, तदर्थं तत्र सिद्धान्तः आविष्क्रियते अथवा सिद्धान्तः अस्माभिः ज्ञायते यत् तत्र श्चुनायोगे इत्यत्र यथासङ्ख्यनियमः न प्रवर्तते इति, केनचनापि योगः भवितुम् अर्हति इति उच्यते। इति एकम् इदम् उदाहरणम्। आम्, यथासङ्ख्यनियमविषयः यदि अत्र पूर्णतया भवतां तादृशानां श्रोतॄणां ये एतं विचारं प्रथमतया शृण्वन्तः सन्ति अथवा किञ्चित् अस्य विचारस्य अवगमने क्लिष्टताम् अनुभवन्तः सन्ति, तर्हि तत्र विशिष्टा चिन्ता कर्तव्या इति नास्ति, मूलस्य तु स्पष्टता कर्तव्या, परन्तु एषः विषयः अवगन्तव्यः एव। यदि समग्रम् अत्सन्धिप्रकरणं वयम् अवगत्य अत्र यावत् प्राप्ताः स्मः तर्हि अस्य विषयस्य तु अवगमनाय भवतां क्लेशः एव नास्ति। येन पूर्वत्र सिद्धं स्थानिवद्भावादिव्यवस्थाः सर्वाः पठिताः ज्ञाताः सम्यक् धारिताः श्रुताश्च सः एतं विचारम् अनायासेन एव सुखेन एव अवगन्तुं शक्नोति। भवतु, द्वितीयं रूपं साधनीयम् अस्ति। द्वितीयं रूपं वर्तते प्रश्नः इति। तस्य रूपसिद्धिः कथं तदुच्यते। अत्र प्रच्छधातुः वर्तते। कस्मिन् अर्थे? प्रच्छज्ञीप्सायां। प्रश्नकरणार्थे अयं धातुः, जीप्सा अर्थे अयं धातुः तत्रुच्यते। प्रच्छजीप्सायां पूर्ववत् नङादि, नाम पूर्ववत् तत्र नङादिप्रत्ययाः भवन्ति इति। कस्मात् धातोः? तत्र प्रच्छ इत्यस्मात् धातोः इत्यर्थः। प्रच्छधातुः छकारान्तः इत्यपि बुद्धौ स्थापनीयं। यथा पूर्वं विच्छ इति धातुः स्वीकृतः किल, तद्वत् अयं प्रच्छधातुः अपि तथा छकारान्तः भवति इति। समीचीनं। तर्हि नङ् प्रत्ययः कृतः, का स्थितिः जाता? प्रच्छ न इति खलु। तर्हि तत्र प्रच्छज्ञीप्सायाम् इति उक्तं खलु। जीप्सा का भवति? ज्ञातुम् इच्छा जीप्सा इत्यपि बुद्धौ स्थापयन्तु। नाम तत्र तेन अर्थज्ञानेन उदाहरणे इतोपि अधिका स्पष्टता भविष्यति इत्यर्थः। समीचीनम्। अस्तु, तर्हि प्रच्छजीं किं कथयति? पूर्ववत् नङादि, नङ् प्रत्ययः पूर्ववत्। केन? पश्यन्तु, तत्र प्रच्छधातुः अपि पठितः वर्तते तस्मिन् सूत्रे। कस्मिन् सूत्रे? येन नङ् इति प्रत्ययः क्रियते। कः? किं सूत्रं? यज याच यत विच्छ प्रच्छरक्षोणं। प्रच्छधातुः अपि अस्ति। अतः का स्थितिः जाता? प्रच्छ न। अग्रे कथयति। तदनन्तरं तदपि अस्ति खलु, छो षूडनुनासिके इत्यादिना सूत्रेण तत्र छस्य शः प्रश्
प्रश् न इति स्थितिः आगता खलु। तत्र कथयति ग्रहिज्या वैवधिः व्यष्टिः वचिति विचिति वृचिति वृचिति भृजितीनाङ् इति च इत्यादिना सूत्रेण सम्प्रसारणमत्र प्राप्तं भवति। अर्थात् प्रच्छधातौ यः रेफः वर्तते तस्य रेफस्य ऋ इति सम्प्रसारणवर्णः प्राप्तः भवति, परन्तु न भवति। सः कुतः न भवति तत्र उच्यते प्रश्ने चासन्नकाले इत्यादि निर्देशात्। यद्यपि तस्य निषेधः सम्प्रसारणस्य अत्र यः कोऽपि नोक्तः सूत्रकारेण, तथापि सूत्रकारेण एकस्मिन् सूत्रे स्वकीयेन प्रयोगेण अयं विषयः तत्र अस्माकं कृते सूचितः अथवा ध्वनितः अथवा निर्दिष्टः अथवा ज्ञापितः यत् प्रश्नशब्दे सम्प्रसारणं न भवति। यदि सम्प्रसारणं भवति स्म तर्हि सः अपि प्रश्ने चासन्नकाले इत्यत्र रेफस्य सम्प्रसारणं विधाय पाठं करोति स्म। कथं पृश्ने तत्र सम्प्रसारणाच्च पूर्वरूपमपि भवति स्म। प्र इत्यत्र विद्यमानस्य अकारस्यापि पूर्वरूपे सति पृश्ने चासन्नकाले इति सः सूत्रं पठति स्म, परन्तु सः सूत्रं तु तथा न पठितवान्। सः सूत्रं प्रश्ने चासन्नकाले इति पठितवान् खलु। अतः एतादृशः सूत्रकारस्य निर्देशः एव अत्र ज्ञापकः भवति यत् प्रश्न इत्यस्मिन् शब्दे ग्रहिजा वै इत्यादिना सूत्रेण प्राप्तमपि सम्प्रसारणं न भवति, प्रश्न इत्येव प्रयोगः भवति। अस्तु, तर्हि किं जातम्? प्रश् न इति स्थितिः जाता। प्रश्न इत्यत्र मेलनेन प्रश्न इति रूपं सिद्ध्यति। प्रश्न इत्यत्र श्चुत्वस्य प्राप्तिः खलु दर्शनीया। स्तोः श्चुना श्चुः। स्तुः कः? तत्र प्रश्न इत्यत्र विद्यमानः नकारः। केन श्चुना योगः कृतः वर्तते? यः तत्र प्रश् इत्यस्य शकारः यः अस्ति तेन योगे सति अत्र नकारस्य ञकारः स्यात्। परन्तु ञकारः यदि स्यात् तर्हि रूपं किं स्यात्? प्रश्न्यः इति अनिष्टः प्रयोगः स्यात्। परन्तु प्रयोगः कः अपेक्षितः? प्रश्नः इत्येव। अतः स च प्रयोगः कुतः सिद्धः? शात् इति सूत्रस्य उपयोगद्वारा। शात् इत्यादिना सूत्रेण शात् इति सूत्रेण तत्र आगत्य नियमः कृतः यत् शात् परस्य तवर्गस्य चुत्वं न भवति। अतः नङ् इत्यस्य नकारस्य ञकारोऽपि न भवति। अतः प्रश्नः इत्येव रूपं तत्र सिद्ध्यति इत्यर्थः। सम्यक्। अग्रे कथयति अत्र वर्गपञ्चमानां नासिकास्थानाधिक्ये अपि तत्तद्वर्गीयैः अस्ति सावर्ण्यम् इति तुल्यास्य सूत्रे अवोचाम इति। नाम तत्र वर्गपञ्चमाः सन्ति खलु। के? यथा चु इत्यत्र स्तु इत्यत्र तथ दध न इति अस्ति। अपि च श्चु स्तोश्चुनाश्चुः इत्यत्र के वर्गाः चर्चिताः? स्तोः इत्यत्र तु तवर्गः तथा दध नकारः। चु इत्यत्र च छ ज झ ञकारः। तर्हि तत्र किं कथयन् अस्ति? अत्र वर्गपञ्चमानां नासिकास्थानाधिक्येपि, नाम नासिकायाः स्थानाधिक्यं भवति। तत्तद्वर्गीयैः सावर्ण्यं नाम सावर्ण्यम् इति, नाम तत्तद्वर्गीयैः वर्णैः सह सावर्ण्यम् अस्ति इति तुल्यास्य सूत्रे वोचाम। तुल्यास्य प्रथमं स्ववर्णम् इत्यत्र अस्माभिः उक्तमेव वर्तते। एवं खलु। अर्थात् तत्र यथा एकम् उदाहरणं किमपि स्वीकुर्वन्तु। हरिष्येते इत्येव क्षन्तव्यः। हरिष्येते इति न। रामश्चिनोति।
अथवा अत्र विष्णः प्रश्नः इत्यत्रापि विचारः कर्तुं शक्यते खलु। विष्णः शकारस्य योगे सति नकारस्य स्थाने तत्र कः प्राप्तः? ञकारः प्राप्तः, परन्तु नकारः कः? स्तुः अस्ति, एवं खलु। स्तुः अस्ति यदि, तर्हि तु मध्ये नकारोऽपि अन्तर्भवति इत्यर्थः। वस्तुतः तु इत्यस्य उच्चारणस्थानं किं? तालु, एवं खलु। तु इत्यस्य तत्र नैव, तु इत्यस्य उच्चारणस्थानं भवति दन्ताः, लुतुलसानां दन्ताः इति वचनेन। तर्हि अत्र यः अन्त्यः वर्तते कः? तथा नकारः। किं तस्य तवर्गे विद्यमानैः अन्यैः वर्णैः सह सावर्ण्यमस्ति वा इत्येतत् अस्ति। कुतः? यतः नकारः दन्तस्थानीयः अस्ति। तर्हि तत्र एवं तु न शङ्कनीयं यत् अत्र नकारापेक्षया अधिकमपि उच्चारणम् अस्य वर्तते। किम्? अनुनासिकः, यमगणनानां नासिका च। अतः नकारस्य नासिका इत्यपि उच्चारणस्थानाधिक्यं वर्तते। अतः एषः नकारः वर्गपञ्चमः यः वर्तते सः स्वस्ववर्गीयेण वर्णेन सह सावर्ण्यं न भजते। चु इत्युच्चारिते सति तत्र च वर्गे नकारस्य अन्तर्भावः न स्यात्। कुतः? नासिका उच्चारणस्थानाधिक्यात्। परन्तु तथा न भवति। तद् अस्माभिः स्पष्टीकरणं तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र एव प्रतिपादितं। तत् स्पष्टीकरणं तत्रैव कृतं वर्तते। कुतः? यतः तत्र नासिका उच्चारणस्थानेषु न परिगणिता, आस्ये न परिगणिता। आस्यं नाम तत्र किं भाष्ये उक्तमासीत्? किं तद् ओष्ठात् प्रभृतिः प्राक् काकलकात् ये वर्णाः अन्तः मुखे अन्तर्भवन्ति ते एव आस्यपदवाच्याः। नासिका तु तत्र नान्तर्भवति इति कृत्वा नासिकायाः उच्चारणस्थानसाम्ये किमपि प्रयोजनमेव नास्ति। नाम सावर्ण्ये नासिकायाः प्रयोजनं नास्ति। उच्चारणस्थानं तदस्ति, परन्तु साम्ये नाम सावर्ण्ये प्रतिपादिते, सावर्ण्ये वक्तव्ये सति नासिकायाः अपेक्षा नास्ति। कुतः? तुल्यास्य प्रयत्नं सवर्णम्। आस्ये च नासिका न अन्तर्भवति इति कश्चन विचारः अस्माभिः। तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र श्रुतः इति भवन्तः जानन्ति। अतः तद् भवन्तः स्मरन्ति न स्मरन्ति यदि तुल्यास्य प्रयत्नं सवर्णम् इति दृष्ट्वा आगच्छन्तु। अयं विचारः अत्र कुतः उक्तः इति ज्ञातं खलु। किं नाम अत्र वर्गपञ्चमानां नासिकास्थानाधिक्ये अपि नाम अत्र कुत्र नाम अस्मिन् सूत्रे एव खलु स्तोश्चुनाश्चुः इत्यत्र चु च छ ज झञ स्तु तु इत्यत्र तथ दधन। अतः नासिकास्थानाधिक्यम् अस्ति तेषां, तथापि वर्गीयैः सह सावर्ण्यं भवत्येव। कुतः? स्थानसाम्यात्। नासिकास्थानाधिक्यम् अस्ति चेत् किं? यतः तस्य सावर्ण्याय उपयोगः न भवति। कुतः? तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र आस्ये नासिकायाः अन्तर्भावः न भवति इत्यस्मात्। अत्र सावर्ण्यस्य अपेक्षा कुतः इति चेत् चु इत्युच्चार्यते सति तस्मिन् च वर्गे ञकारोऽपि अन्तर्भवेत् इति। तत्र अधिका नाम चु इति स्वसवर्णिनां तत्र किमुक्तम्? अणुदित्सवर्णस्य च प्रत्ययः अण अविधीयमानः अण उदित् च सवर्णानां ग्राहकः भवति। तर्हि च छ ज झ एते तु सवर्णिनः सन्ति, ञ सवर्णी नास्ति इति कथयितुं न शक्नुमः।
अत्र नासिका इति उच्चारणस्थानम् अधिकं वर्तते, तत्तु अन्येषां नास्ति। अतः एषः अत्र चवर्गेण अन्तर्भवति इति वक्तुं न शक्नुमः। कुतः? यतः सावर्ण्याय तावत् नासिकायाः अपेक्षा न भवति तुल्यास्य परितनं सवर्णम् इत्यत्र आस्यस्य अर्थः भवति ओष्ठादारभ्य कण्ठकूपं यावत्, अर्थात् तदेव कण्ठकूपो नाम प्राक् काकलकात् इति भाष्ये उक्तं, तस्य च अर्थः अस्माभिः पूर्वं स्फुटीकृत एव। सम्यक्। अतः नाम चु द्वारा ञकारं तु द्वारा नकारम् अपि भवन्तः यथा गृह्णीयुः, तदर्थं पूर्वं कृतः विचारः अत्र स्मारितः व्याख्यात्रा, अन्यः विशेषः कोऽपि नास्ति इत्येव। पठितां व्यवस्थां स्मारयन् अस्ति स्पष्टप्रतिपत्त्यर्थं, तावदेव। विषयस्तु अत्र अयमेव। अस्माभिः विष्णः प्रश्नः इत्यत्र प्राप्तस्य च्युत्वस्य निषेधः शात् इत्यनेन सूत्रेण क्रियते, तावदेव। अपि च यथासङ्ख्यनियमस्य अत्र न भवत्युपस्थितिः इत्यपि अस्माभिः सिद्धान्तः ज्ञायते, नाम योगे सति इत्यर्थः। तत्र एतेन इदमेव ज्ञापकं भवति, शात् इति निषेधः एव ज्ञापकः भवति इत्यर्थः। समीचीनम् इति एतावान् विशेषः तत्र शात् इति सूत्रगतः भवति। इदानीम् अस्माभिः ग्रन्थस्य अग्रिमं सूत्रं पठनीयं वर्तते। अष्टाध्याय्यान्तु तावत् तत्र शात् इति सूत्रम् अग्रे वर्तते, परन्तु स्तोश्चुनाश्चुः इति सूत्रं पूर्वं वर्तते। नाम स्तोश्चुनाश्चुः ष्टुनाष्टुः नपदान्ताटोरनान्तोः षि शात् एवं क्रमः। अतः इदानीं वयं पुनः अष्टाध्याय्याः क्रमम् अनुसरन्तः स्तोश्चुनाश्चुः इति यदेकं सूत्रं पठितं ततः अग्रिमं सूत्रं पठन्तः स्मः। एतावता श्च्युत्वसन्धिविवेचनम् अपि सम्पन्नं भवति। तत् नाम हल्सन्धौ अर्थात् व्यञ्जनसन्धौ प्रथमः भेदः भवति श्च्युत्वसन्धिः इति, प्रथमः अवान्तरभेदः भवति श्च्युत्वसन्धिः इति। तस्य श्च्युत्वस्य समग्रम् अपि विवरणम् एतावता समाप्तं भवति। श्च्युत्वविषये इतः ऊर्ध्वं नास्ति किमपि अष्टाध्याय्याम् इति दार्ढ्येन वक्तुं शक्यते। श्च्युत्वसन्धिविषये, च्युत्वविषये तु कदाचित् अन्यत्र स्यादपि, श्च्युत्वविषये अयमेव विषयः। इदानीं द्वितीयः भेदः हल्सन्धिप्रकरणस्य तत्र भवति आरब्धः। स च एवं ष्टुत्वम् इति। अतः तदर्थं ष्टुत्वस्य पठनाय अस्माभिः सूत्रं पठनीयं। सूत्रं भवति ष्टुनाष्टुः इति। ष्टुना इत्यत्र तृतीया विभक्तिः एकवचनं भवति। ष्टुः इत्यत्र प्रथमा विभक्तिः एकवचनं भवति। ष्टुना इत्यत्र कथं विग्रहः? षच टुश्च ष्टुः तेन ष्टुना समाहारद्वन्द्वः वर्तते। पुंस्त्वं तु आर्षत्वात्। ष्टुः इत्यत्र कथं विग्रहः? षच टुश्च ष्टुः इत्यत्रापि तथैव एवं खलु। शुच टुश्च अत्रापि समाहारः एव, परन्तु समाहारे सत्यपि पुंलिङ्गता तु तत्र आर्षा, अर्थात् आर्षत्वात् पुल्लिङ्गत्वम् अत्र ज्ञातव्यं। यथा गतसूत्रे अस्माभिः विचारः कृतः स्तोः श्चुनाश्चुः इत्यस्मिन् सूत्रे, साक्षात् तद्वदेव अत्रापि विचारः भवति इत्यर्थः। समीचीनं भवतु। किं कथयति व्याख्याता?
स्तोः इत्यनुवर्तते, संहितायाम् इत्यपि अनुवर्तते। अस्तु, स्तोः इत्यनुवर्तते, तदाह स्तोरिति। सूत्रार्थं पश्यन्तु। स्तोः षष्ठी अस्ति खलु तत्र, अतः स्तोः स्थाने इत्यर्थः। ष्टुना योगे पूर्वं कस्य योगः, केन योगः उक्तः, केन सह योगः पूर्वम् उक्तः? स्तुना सह योगः। इदानीं केन सह योगः उच्यमानः वर्तते? ष्टुना सह योगः। ष्टुः कः? षकारः टवर्गश्च इति अवधानं कर्तव्यं। स्तोः ष्टुना योगे ष्टुः स्यात्, नाम स्तोः स्थाने ष्टुत्वं भवति इत्यर्थः। कदा? ष्टुना योगे सति इत्यर्थः। सम्यक्। व्याख्याता कथयति अत्रापि स्थान्यादेशानां यथासङ्ख्यं न तु ष्टुयोगे इत्यत्र। नाम स्थानिनः सन्ति के? सकारः तवर्गवर्णाश्च, आदेशाः के? षकारः मूर्धन्यः टवर्गवर्णाश्च। अतः तस्य तस्य स्थानापन्नस्य अथवा तत्तत्सङ्ख्याकस्य स्थानिनः स्थाने तत्तत् स्थानापन्नः आदेशः एव भवति। प्रथमः स्थानी चेत् आदेशोऽपि प्रथमः, एवं द्वितीयः स्थानी चेत् आदेशोऽपि द्वितीयः, एवमेव अग्रे तृतीयः, चतुर्थः, पञ्चमः, षष्ठः च। एवं खलु? तदेव कथयति तद् न तु ष्टुयोगे इत्यत्र। नाम येन योगः वर्णेन अपेक्षितः अथवा यैः वर्णैः योगः अपेक्षितः तत्र यथासङ्ख्यनियमो न, तत्र वर्णः अग्रे पृष्ठे भवितुम् अर्हन्ति इत्यर्थः। समीचीनम्। उदाह्रियते रामषष्ठः इति, एवं खलु? तर्हि अत्रापि स्थितिः कथं पश्यन्तु, स्वयमेव लिखन् अस्ति स्थितिं। रामस् षष्ठ इति, एवं किल? अतः तत्र तदेव रामशब्दात् सुप्रत्ययः प्रथमाविभक्तेः एकवचने स् इति अवशिष्यते, रामस् षष्ठ इति। अतः अस्य स् इति वर्णस्य स्थाने षकारो भवति। रामष् षष्ठ नाम कथं षकारः भवति तदेव कथयति। इति स्थिते षकारयोगात्, नाम षष्ठ इत्यत्र आद्यः यः षकारः अस्ति तेन योगः कृतः वर्तते, सः च ष्टुः। कथयति सस्य ष्टुत्वेन शः, नाम सकारः स्तु मध्ये प्रथमः, तस्य स्थाने ष्टु मध्ये यः प्रथमः सः एव आगन्तुं शक्नोति। सः कः? षकारः। अतः रामष् षष्ठ, रामषष्ठः इति सन्धिं विधाय तत्र रूपं भवति इत्यर्थः। सम्यक्। अग्रे कथयति अत्रापि ष्टुना योगः इत्यत्र न यथासङ्ख्यम् इत्यस्य प्रयोजनं दर्शयितुं सकारस्य टवर्गयोगे अपि उदाहरति इति। साक्षात् गतसूत्रे नाम ष्टुना योगे इत्यस्मिन् सन्दर्भे यथासङ्ख्यनियमः न प्रवर्तते इति। अतः तस्य प्रयोजनं दर्शयितुं, नाम न प्रवर्तते इति वचनस्य इति सिद्धान्तस्य प्रयोजनं दर्शयति किं? नाम सकारस्य टवर्गयोगे अपि उदाहरति, उदाहरणं ददाति। एतावता तु अस्माभिः यत् प्राक्तनम् उदाहरणं दृष्टं रामस् षष्ठ इत्यत्र, तत्र रामस् इत्यत्र सकारः स्तु मध्ये प्रथमः, तस्य स्थाने येन आगन्तव्यं सः ष्टु मध्ये प्रथमः, येन योगः अस्ति सः अपि षष्ठः इत्यस्य षकारः प्रथमः एव। सम्यक्। तत्र यथासङ्ख्यनियमः अस्ति इतीव भाति, परन्तु सः न सिद्धान्तः। नाम येन योगः अपेक्षितः सः यथासङ्ख्यत्वेन एव तत्र उपस्थितः भवतु इति नास्ति। रामषष्ठः इत्यत्र तु संयोगवशात् लब्धः सः षकारः षष्ठः इत्यस्य, वा न वा? परन्तु अयं नियमः नास्ति। अतएव तत्र यथासङ्ख्यनियमं भङ्क्त्वा बोधञ्च कारयितुं
तत्र सकारस्य टवर्गयोगे अपि ष्टुत्वस्य उदाहरणं प्रस्तौति उदाहरति इत्यर्थः। किं तद् रामष्टीकते इत्यत्र पश्यन्तु। तर्हि तत्र रामस् टीकते इति स्थितौ टीकते इति क्रियापदं। कः तत्र धातुः? तं धातुं लिखति किं? टीकृगतौ इति। अतः रामस टीकते। अत्र पश्यन्तु, रामस इति स्तु मध्ये प्रथमः, तस्य स्थाने आगमिष्यति प्रथमः एव कः? षकारः, रामश् इति। परन्तु येन योगः वर्तते सः ष्टु मध्ये, ष्टुना योगः यः उक्तः अस्ति सः ष्टु मध्ये प्रथमः नास्ति, सः तु द्वितीयः अस्ति। अतः यथासङ्ख्यनियमः अत्रापि न प्रवर्तते, अन्यथा अत्र सकारस्य षकारः एव न स्यात्, रामस्टीकते इत्येव निष्ठः प्रयोगः स्यात्। अतः प्रकृते तत्र टकारेण योगे सत्यपि ष्टुत्वं भवतु इति एतदर्थं यथासङ्ख्यनियमस्य अत्र अप्रवृत्तिः उच्यते। अतः रामष् टीकते इत्यत्र मेलनेन रामष्टीकते इति भवति उदाहरणं सिद्धम्। ततः तत्र इदं द्वितीयम् उदाहरणं साधितं। तृतीयम् उदाहरणं पश्यामः। किमस्ति? पेष्टा। तद् व्याख्यात्रा नोदाहृतम् इदम् उदाहरणं, परन्तु मूले पश्यन्तु किं तत्र पिष् नाम पेष्टा इत्यस्य रूपसिद्धिः कथं कर्तव्या? पिष्लृ पेषणे इति धातुः भवति, पिष्लृ इति लिदितधातुः, तस्य किमवशिष्यते? पिष् इति अवशिष्यते। पिषधातोः त्रिच् प्रत्ययः, पिषतृ। पिषतृ इत्यवस्थायां ष्टुनाष्टुः इत्यनेन त्रिच् प्रत्ययस्य यः तकारः वर्तते खलु तस्य ष्टुत्वं भवति। कुतः? यतः ष्टुना योगः वर्तते, सः ष्टुः कः? पिषधातौ विद्यमानः षकारः। पुगन्तलघुपदस्य च इत्यनेन पिषधातौ विद्यमानः यः इकारः तस्य गुणः अपि भवति, पेष् इति। पेषतृ ष्टुत्वं पेष्टृ, पेष्ट्र इति मूलप्रातिपदिकं भवति। तर्हि यथा कर्तृ इति ऋकारान्तस्य प्रथमाविभक्तेः एकवचने कर्ता इति सिद्ध्यति, शब्दाधिकारे साधयिष्यामश्च वयं, तद्वत् अत्र पेष्ट्र इत्यस्य धातोः प्रथमाविभक्तेः एकवचने पेष्टा इति रूपं भवति। तत्र ष्टुत्वम् एतेन सूत्रेण, केन? ष्टुनाष्टुः इत्यनेन। सम्यक्। अग्रिमम् उदाहरणं तट्टीका। विग्रहः उच्यते किं? तस्य टीका इति विग्रहः। समासे तद् टीका इति जायते। कथयति? इति स्थिते ष्टुत्वेन दस्य डत्वे चर्त्वं। नाम ष्टुत्वं भवति, नाम स्तोः, स्तुः कः? दकारः, तस्य स्थाने डत्वं, नाम ष्टुत्वेन डकारः लभ्यते। त थ द ट ठ ड तृतीयः डकारः एव, तृतीयस्य दकारस्य स्थाने तृतीयः डकारः एव आगच्छति। अतः तड् टीका इति जायते। तड् टीका इत्यवस्थायां तदनन्तरं चर्त्वं भवति, केन? खरिच, खरिपरे झलाञ्चरः स्युः, डकारस्य टकारः आगच्छति। खरिच इति सूत्रं तु अग्रे पठिष्यति इत्युक्तम् एव। अतः तट् टीका मेलनेन तट्टीका इति रूपं भवति सिद्धम् इत्यर्थः। सम्यक्। चतुर्थम् उदाहरणं पश्यामः। चक्रिन् ढौकसे। चक्रिन् इति शब्दः सम्बोधने, चक्रिन् इति नकारान्तस्य शब्दस्य चक्री, चक्रिणौ, चक्रिणः इति भवति। अतः हे चक्रिन् ढौकसे। ढौकसे अर्थात् को अर्थः? ढौकृगतौ इति धातुः वर्तते आत्मनेपदी। अतः ढौकसे इत्यवस्थायाम् इति कथयति इति स्थिते टवर्गयोगात् नस्य टुत्वेन णत्वं। चक्रिन् इति अस्ति खलु, नकारः सः अस्ति स्तुः, तस्य स्तोः स्थाने टवर्गेण योगः अस्ति। कः सः टवर्गः? ढौकसे इत्यत्र विद्यमानः ढकारः। अतः
स्तोः स्थाने ष्टुत्वम् अर्थात् अस्य नकारस्य स्थाने टकारः टवर्गः एव आगच्छति। तर्हि नकारः कथितः पञ्चमः, तर्हि पञ्चमः एव अस्य स्थाने आगत्य णकारः तिष्ठति। ढढढण अतः चक्रीण इति भवति। चक्रिण् ढौकसे मेलनेन चक्रिण्ढौकसे इति रूपं सिद्ध्यति। एवञ्च इदमपि तत्र चतुर्थम् उदाहरणमस्य सूत्रस्य अत्र प्रस्तुतम्। अतः अवधानेन येषु उदाहरणेषु चिन्तनं कर्तव्यं। वयम् अग्रिमं सूत्रम् आदाय ष्टुत्वस्य निषेधविधायकं सूत्रम् आदाय अग्रिमे पाठे प्रस्तुताः भवामः। अद्यतनपाठे तावत् एतावानेव विषयः अत्र पठ्यते। मुनित्रयं नमस्कृत्य वृत्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हल्सन्धिप्रकरणस्यास्य अयं द्वितीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।